ओं सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः धूमकेतुर्गणाध्यक्षो बालचन्द्रो गजाननः विद्यारम्भे विवाहे प्रवेशे निर्गमे तथा शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजम् अभीप्सितार्थसिद्ध्यर्थं पूजितो यस्सुरासुरैः सर्वेष्वारम्भकार्येषु त्रयस्त्रिभुवनेश्वरः आपदामुपहर्तारं दातारं सर्वसम्पदां सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके विश्वेशं माधवं दुण्डिं दण्डपाणिं च भैरवम् श्रीलक्ष्मीनारायणाभ्यां नमः। वाणी हिरण्यगर्भाभ्यां नमः। अरुन्धतीवतिष्ठाभ्यां नमः। इष्टदेवताभ्यो नमः। ग्रामदेवताभ्यो नमः। वास्तुदेवताभ्यो नमः। सर्वेभ्यो देवेभ्यो नमः। इत्युच्चार्य नमस्कारं कृत्वा एतत्कर्म प्रदान श्री सांग सपरिवार समेत रुक्मिणी पाण्डुरंगाभ्यां नमः। अपवित्र पवित्रो वा सर्वावस्थांगतोऽपि वा आचम्य केशवाय स्वाहा माधवाय स्वाहा विष्णवे नमः। मधुसूदन त्रिविक्रमाय नमः। श्रीधराय नमः। पद्मनाभाय नमः। संकर्षणाय नमः। प्रद्युम्नाय नमः। पुरुषोत्तमाय नमः। नारसिंहाय नमः। जनार्दनाय नमः। हरये नमः। श्रीकृष्णपरब्रह्मणे नमो नमः। प्रणवस्य परब्रह्म रुचिः परमात्मा देवता प्राणायामे विनियोगः। ॐ भूः यो देवस्य विदास्माक् ॐ तपः ॐ सत्यं यो देवस्य विदास्माकं धियो धर्मादिगोचरेत्। ॐ आपो ज्योतिरसोमृतं ब्रह्म भूर्भुवस्सु वरोम्। अद्य संकल्पः शुभाभ्यां शुभे शोभने मंगले मुहूर्ते श्री श्वेतवराहकल्पे कलियुगे भरतवर्षे जम्बूद्वीपे दक्षिणे तीरे बौद्धावतारे अस्मिन् वर्तमान व्यावहारिक चान्द्रमानेन दक्षिणायने आषाढ़मासे अद्य एकादश्यां तिथौ शुभवासरे विशेषण विधिष्ठायां शुभतिथौ श्रीमान् श्रीमतः विश्वामित्रगोत्रोद्भवस्य वसिष्ठगोत्रोद्भवस्य
महागणपतिस्मरणं करिष्ये। ओं गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमम्। महागणपतये नमः। निर्विघ्नं कुरु। तदङ्गकलशार्चनं करिष्ये। कलशं गन्धपुष्पाक्षतैरभ्यर्च। कलशस्य मुखे विष्णुकण्ठे रुद्रसमाश्रितः। उक्षोदसागरातर्वे सप्तद्वीपावसुन्धरा। अङ्गैश्चैताः सर्वे कलशान्तसमाश्रिताः। आयान्तु देवपूजार्थं दुर्दक्षयकारकाः। नर्मदे सिन्धु कावेरि जलेऽस्मिन् सन्निधिं कुरु। भागीरथीति विख्याताः पञ्चगङ्गा प्रकीर्तिताः। आकलशे एषु धावति पवित्रे परिहृजते। इमं मे वरुणशुद्धि हवामद्या च मृळया। अस्मिन् कलशे सकलतीर्थाधिपतिं वरुणं ध्यायामि। कलशदेवताभ्यो नमः। गन्धाक्षतपत्रपुष्पाणि समर्पयामि। कलशोदकेन देवं सम्प्रोक्ष्य पूजाद्रव्याणि सम्प्रोक्ष्य आत्मानं च सम्प्रोक्ष्य अपवित्रपवित्रो वा दुर्वावस्थाङ्गतोऽपि वा। सर्वाणि स्थलानि शरीराणि द्रव्याणि शुचीनि भवन्तु। आगमार्थं तु देवानां गमनार्थं तु रक्षताम्।
घण्टासुतवर्णाय नमः गन्धाक्षतपत्रपुष्पाणि समर्पयामि पाञ्चजन्याय विद्महे पावमानाय धीमहि शङ्खदेवताभ्यो नमः गन्धाक्षतपत्रपुष्पाणि समर्पयामि भोदीपदेवि रूपस्त्वं कर्मसाक्षीश्च विघ्नकृत दीपदेवताभ्यो नमः गन्धाक्षतपत्रपुष्पाणि समर्पयामि पृथ्वीत्वया दता लोका देवी त्वं विष्णुना धृता कर्मभूम्यै नमः गन्धं समर्पयामि कर्मभूम्यै नमः हरिद्रां कुङ्कुमसकलसौभाग्यद्रव्याणि समर्पयामि कर्मभूम्यै नमः पूजार्थे पुष्पाणि समर्पयामि कर्मभूम्यै नमः सर्वोपचारार्थे अक्षतान् समर्पयामि समुद्रवसने देवी पर्वतस्थनमण्डले कर्मभूम्यै नमः नमस्कारान् समर्पयामि अथ पूजनीयदेवताध्यानं समचरणसरोजं साञ्जनीनामृतापं जगननिहितपानिं मण्डलं मण्डलानां तरुणतुलसीमालां कन्धरं कञ्जनेत्रं सदयधवलहासं विठ्ठलं चिन्तयामि भीमातीरनिवासाय पण्ढरीपुरवासिने पाण्डुरङ्गप्रकाशाय विठ्ठलाय नमो नमः लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गदामेश्वरीं दासीभूत श्रीमन्मन्दकटाक्षलब्धविभवद्ब्रह्मेन्द्रगङ्गाधरां त्रिकुटुम्बिनीं सरसजां वन्दे मुकुन्दप्रियां रुक्मिणीपाण्डुरङ्गाभ्यां नमः ध्यायामि ध्यानं समर्पयामि ॐ सहस्रशीर्षा पुरुषसहस्राक्षसहस्रपात् सभूमिं विश्वतो वृत्वात्यतिष्ठतजाङ्गुलं ॐ पुरुष एवेदं सर्वं यद्भूतं यच्च भव्यम् उताम्रो तत्त्वस्येषा नो यदन्येनातिरोहति ॐ एतावानस्य महिमातोज्जायाश्च पूरुषः पादोऽस्य विश्वा भूतानि त्रिपादस्यामृतं दिवि ॐ त्रिपादोर्ध्वौ दैत्पुरुषपादोऽस्येहा भावत्पुनः ततो विश्वं व्यक्रामत्शासनानशने अभि ॐ तस्माद्विराडाजायत विराजो अधिपूरुषः स जातोऽत्यारच्यत पश्चात् भूमिमथो पुरः पुरुषेण हविषा देवायज्ञमतन्वता वसन्तोऽस्यासीदाज्यं ग्रीष्म इद्म शरद्धभिः आपोहिष्टाम यो भवस्तान ऊर्जेदधातना यो वश्यवता मोरदस्तस्य भादयते हनाः तस्मा अरङ्गमामवो यस्य क्षयाय जन्माधा साङ्गसपरिवारसमेत रुक्मिणी पाण्डुरङ्गाभ्यां नमः पयादि पञ्चामृतस्नानं समर्पयामि पयस्नानम् ॐ आप्यायस्व समेतु ते विश्वतः सोमवृष्ण्यम् रुक्मिणी पाण्डुरङ्गाभ्यां नमः पयस्नानं समर्पयामि आप्यायस्व मदिन्तमसोम विश्वेभिरंशुभिः
भवानः शुश्रवस्तमस्सखा आवृते सन्ते पयांसि समूयन्तु वाजाः संवृष्ट्यान्यभिमा तिशाः आप्यायमानो अमृताय सोमधिविश्रवां स्युत्तमानिधिश्वा अतो देवा आवन्तु नो यतो विष्णुर्विचक्रमे पृथिव्या सप्तधामाभिः पयस्नानं समर्पयामि पयस्नानान्तरं पुनः शुद्धोदकस्नानं दधिस्नानं समर्पयामि ॐ दधिक्रावणो अकारिषञ्जिष्णोरस्वस्य वाजिनाः रुक्मिणी पाण्डुरङ्गाभ्यां नमः दधिस्नानं समर्पयामि ॐ दधिक्रावणो अकारिषञ्जिष्णोरस्वस्य वाजिनाः दधिस्नानं समर्पयामि रुक्मिणी पाण्डुरङ्गाभ्यां नमः दधिक्रावणो अकारिषञ्जिष्णोरस्वस्य वाजिनाः इदं विष्णुर्विचक्रमे त्रेधा निदादे पदम् दधिस्नानं समर्पयामि दधिस्नानान्तरं पुनः शुद्धोदकस्नानम् मनसा वाचमक्राता रुक्मिणी पाण्डुरङ्गाभ्यां नमः दधिस्नानं समर्पयामि दधिस्नानान्तरं पुनः शुद्धोदकस्नानम् पदं समोढमस्य पां सुरे रुक्मिणी पाण्डुरङ्गाभ्यां नमः दधिस्नानं समर्पयामि दधिस्नानान्तरं घृतस्नानम् ॐ घृतं मीमिक्षिरे घृतमस्य योनिर्घृते श्रितो घृतं वस्य धाम त्रीणि पदा विचक्रमे विष्णुर्गोपादाभ्यः रुक्मिणी पाण्डुरङ्गाभ्यां नमः घृतस्नानं समर्पयामि घृतस्नानान्तरं पुनर्शुद्धोदकस्नानम् शुद्धोदकस्नानं समर्पयामि रुक्मिणी पाण्डुरङ्गाभ्यां नमः रुक्मिणी पाण्डुरङ्गाभ्यां नमः मधुस्नानं समर्पयामि ॐ मधुवादारतायते मधुक्षरन्ति सिन्धवः मधुनक्तमुतोषसो मधुमत्पार्थिवं व्रजाः मधुमान्नो वनस्पतिर्मधुमाम् अस्तु सूर्याः रुक्मिणी पाण्डुरङ्गाभ्यां नमः विष्णोः कर्माणि पश्यत यतो व्रतानि पस्पशे मधुस्नानं समर्पयामि शर्करया स्नपयामि स्वादुपवस्वदिव्याय जन्माने स्वादुरिन्द्राय सुहवीतु नाम्ने तद्विष्णोः परमं पदं सदा पश्यन्ति सूरयाः रुक्मिणी पाण्डुरङ्गाभ्यां नमः शर्करास्नानं समर्पयामि शर्करास्नानान्तरं पुनः शुद्धोदकस्नानं समर्पयामि फलोदकस्नानम्
रुक्मिणी पाण्डुरङ्गाभ्यां नमः फलोदकस्नानं समर्पयामि या फलनीर्या अफला अपुष्पायाश्च पुष्पिणी फलोदकस्नानं समर्पयामि फलोदकस्नानान्तरं पुनः शुद्धोदकस्नानम् विष्णोः कर्माणि पश्यत यतो व्रतानि पस्पशे तद्विप्रासो विपन्यवो जागृवां सस्यमिन्धते रुक्मिणी पाण्डुरङ्गाभ्यां नमः पयादि पञ्चामृतस्नानं समर्पयामि पयादि पञ्चामृतस्नानान्तरं पुनः शुद्धोदकस्नानं समर्पयामि महाभिषेकस्नानम् ॐ सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् पुरुष एवेदं सर्वं यद्भूतं यच्च भव्यम् एतावानस्य महिमातोऽध्यायाश्च पुरुषः पादोर्ध्वौ दैत्पुरुषपादोऽस्येह भवत्पुनः तस्माद्विराळा जायत विराजो अधिपुरुषः यत्पुरुषेण हविषा देवा यज्ञमतन्वता तयज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तस्माद्यज्ञात् सर्वहुतः सम्भृतं बृहदाद्यम् तस्माद्यज्ञात् सर्वहुतरजः सामानि जज्ञिरे तस्मादश्वा जायन्त ये केचो भयादातः यत्पुरुषं यदा दुःखतिधाव्या कल्पयन् ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः चन्द्रमा मनसो जातश्चक्षुः सूर्यो अजायत नाभ्या आसीदन्तरिक्षं शीर्ष्णोद्यौ समावर्तत सप्तास्या आदन्परिधयस्त्रिःसप्तसमिधः कृताः यज्ञेन यज्ञमायजन्त देवास्तानि धर्माणि प्रथमान्यासन् देव आवन्तु नो यतो विष्णुर्विचक्रमे यं विष्णुर्विचक्रमे त्रेधानि दाधे पदम् त्रीणि पदा विचक्रमे विष्णुर्गोपादाभ्यः विष्णोः कर्माणि पश्यत यतो व्रतानि पस्पशे विष्णोः परमं पदं सदा पश्यन्ति सूरयाः तद्विप्रादो विपन्यवो जागृवां सस्यमिन्धते विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो बाहुरुत विश्वतस्पात् सम्बाहुभ्यां धमाति सम्पदत्रय द्यावा भूमि जनयन् देव एक अयं मे हस्तो भगवानयं मे भगवत्तरः रुक्मिणी पाण्डुरङ्गाभ्यां नमः पञ्चामृतस्नानं समर्पयामि पञ्चामृतस्नानान्तरं पुनः शुद्धोदकस्नानं समर्पयामि अभिषेकस्नानम्
ॐ स्वादिष्टया पवस्व सोमधाराय इन्द्राय पातावे सुतः परिबोधातामो भवमं हिष्टो वृत्रहन्तामः परशिराधो मघोना स्वामच्छाचरामसि तदिदर्थं दिवे दिवे इन्दोत्वेन आशसाः तमीमन्वी समर्या गृह्णन्ति योषाणो दश स्वसा आरप्पार्ये दिवि अभीममग्न्या उत श्रीणन्ति धेनवशिषुं सोममिन्द्राय पातावे पवस्वदेव वीरति पवित्रं सोमरं ह्या इन्द्रामिन्दो वृषामीशा अधोक्षत प्रियं मधुधारा सुतस्य वेदसाः अपोवासिष्ठ सुक्रतोः समुद्रो अप्सुमा मृदे विष्टम्बो धरुणो दिवः सोमः पवित्रे अस्मयुः गिरस्त इन्दवोजासामरमृज्यन्ते अपस्युवाः याभिर्मदाय शुम्भासे अस्मभ्यमिन्दविन्द्रयोर्मध्वः पवस्वधाराय पर्जन्यो वृष्टिमां इव एष देवो अमर्त्यः पर्णवीरीव दीयति अभिद्रोणान्यासदम् एष देवो विपन्युभिः पवमानरताजुभिः हरिर्वाजाय मृज्यते एष देवो राधर्यति पवमानो दशस्यति आविष्कृणोति भग्वनुम् एष दिवं विधावति तिरोर्जां सिधाराय पवमानः कनिक्रदत् एष प्रत्नेन जन्माना देवो देवेभ्यः सुतः हरिः पवित्रे अर्षति सनाजसोमजेशी च पवमानमयश्रवाः अथा नो वस्या संस्कृधी सनादक्षामुदक्रतुमपासो ममृधो ओजहि अथा नो वस्या संस्कृधी त्वं सूर्येण आभाजत वक्रत्वातवोतिभिः अथा नो वस्या संस्कृधी अभ्यर्षस्वायुधसो मद्विबर्ह संरयिम् अथा नो वस्या संस्कृधी त्वां यज्ञैराविवृधन् पवमानविधर्मणि अथा नो वस्या संस्कृधी समिद्धो विश्वतस्पतिः पवमानो विराजति प्रीणन् वृषाकनिक्रदत् लीलेऽन्यः
जातैर्जहते बृहद्वारो देवीर्हिरण्यैः पवामानेन सुष्टुताः उभा देवान चक्षसा होता आराधयिव्या आहुवे पवामान इन्दो वृषा कष्टारमग्रजां गोपां पूरो यावा नमाहुवे इन्दुरिन्द्रो वृषा हरिः पवामान प्रजापतिः विश्वे देवा स्वाहा आकृतिं पवामानस्यागता वायुर्बृहस्पतिः सूर्योऽग्निरिन्द्रः सजोषातः अभिद्यं मद्यं मदमिन्दविन्द्र इति क्षरा अभिवाजिनो अर्वातः अनुद्रप्सा स इन्दव आपो न प्रवता आसरन् पुनाना इन्द्रमाशता तङ्गोभिर्वृषाणं रसं मदाय देववीतये सुतम्भराय संसृजा आत्मा यज्ञस्य रंह्या सुश्वानपावते सुतः प्रत्नन्निपाति काव्यम् असृग्रमिन्दावपथा धर्मन् नृतस्य सुश्रियाः विदाना अस्य योजानम् प्रयुजो वाचो अग्र्यो नशावा चक्रधध्वने सद्मापि सत्यो अध्वरः पवमानो अभिस्मृतो विशो राजे एव सीदति यदि मृण्वन्ति वेदसाः वायुमिन्द्रमश्विना साकं मदेन गच्छति ऋणायो अस्य धर्माभिः अस्मभ्यं रोदसी रजं मध्वो वाजस्य सातजे श्रवो वसो निसञ्जीतम् पुनानाथश्च मोषदो गच्छन्तो वायुमश्विना तेनो धान्तु सुवीर्यम् पुनानः कलशेष्वावस्त्राण्यरुषो हरेः परिगव्यानियम्यता वृष्टिं दिवः परिस्रवद्युम्नं पृथिव्या अधि सोः सोमपृत्सुधाः परिप्रिया दिवः कविर्व्यांसि नप्यो अर्हितः स्वानो याति कविक्रातुः ससूनुर्मातरासुचिर्जातो जाते अरोचयत् महान् महीर्तावृथा इंदोमिन्द्रतमो व्रते अवाकल्पेषु नः पुमस्तमांसि सोमयोध्या तानि पुनानजङ्घनः
पवमानमहिश्रभोगामश्वं राशि वीरवत् सना मेधां सना स्वाहा हिन्वानासोरथा इव दधन् विरेगभस्त्योः भरा सहकारिणामिव परेसुवानास इन्दवो मदाय बर्हणा गिरा सुता अर्हन्ति धारया अपद्वारामतीनां रत्नार्ण्वन्ति कारवाः कृष्णो हरस आयवाः नाभानाभिन्न आदते चक्षुश्चित्सूर्ये स च कवेरपत्यमादुहे उपास्मै गायता नरः पवमानायेन्दवे अभिदेवाौ इयक्षते स नः पवस्वशङ्गवेशञ्जना यशमर्वते सम्राजन्नोषधीभ्यः हस्तस्युतेभिरद्रेभिः सुतं सोमं पुनीतन मधावाधावता मधु अमित्रः वितर्षणिः पवस्व सोमशङ्गवे देवेभ्यो अनुकामकृत् पवमानसुवीर्यं रयिंसो मरिरीहिनः इन्दविन्द्रेण नो युजा अभिविप्रा अनूषतगावो वत्सन्न मातराः इन्द्रं प्रवाचमिन्दोरिष्यति समुद्रस्याधिविष्टपि चिन्वन्कोशम् अधश्च्युतम् अभिप्रियादिवस्पदा सोमो हिन्वानो अर्हति विप्रस्य धाराया कविः पुनानो अर्हति सहस्रधारो अत्याविः वायोरिन्द्रस्य निष्कृतम् पवन्ते वाजसातये सोमाः सहस्रपाजसः गृणाना देववीतये तेन सहस्रिणं रयिं भवन्तामासु वीर्यं सुवाना देवास इन्दवः वाश्रा अर्हन्तीन्दवोऽभिवत्सन्नधेनवः तथन्विरेगभस्त्योः अपघ्नन्तो अराम्णः पवमाना स्वर्दृशाः यो न अमृतस्यासीदत गिराजदेशबन्धवः पञ्चव्राता अपस्यवाः परिष्कृण्वन्ति धर्णसिम् निरीणानो विधावतिजहच्छर्याणितान्वा अत्रासञ्जिघ्रते युजा अतिश्रितीतिरश्चता गव्याजी गात्कण्व्या
वग्नुमीयर्तियं विदे परे दिव्या निवर्षद्विश्वानि सोमपार्थिवा वसूनियाश्च स्मयुः एषपुरोधी याजिते बृहते देवतातये यत्रामृता आसते एष शृङ्गानिधोधो भक्षिषीते योथ्यो अवृढ नृम्णा तथा न ओजसा एषवसूनि पिप्दना परुषाय इवां अति अवसादे एषु गच्छति एतमुत्यन्त सक्षिपो अमृदन्ति सप्तधीतयाः स्वायुधं मदिन्तामम् कृत्वा दक्षस्य रथ्यमपोपसा नमन्धसा गोढामण्वे सुषश्चिम प्रभुनानस्य चेतसा सोमः पवित्रे अर्हति कृत्वा सधस्थमसदत् पुनानो रूपे अव्यये विश्वा अर्हन्नभिश्रियः शूरो न घोषो तिष्ठति विपश्चितन्तना पुनान आयुषो अव्यो वारं विधावति अभिसुवानास इन्दवो वृष्टयः पृथिवीवीव इन्द्रं सोमासो अक्षरन् कलशेषु धावति पवित्रे परेढिच्यते उक्थैर्यज्ञेषु वर्धते अभिविप्रा अनूषितगौर्धं यज्ञस्य कारवाः तथा नाश्चक्षासि प्रियम् मधोर्धारामनुक्षर तीव्रस्तधस्थमासदः चारुतय पीतये त्वं विप्रस्त्वं कविर्मधु प्रजातमन्धसः मदेषु सर्वधासि आयो विश्वा निवार्यावसो निहस्तायोर्दधे मदेषु सर्वधासि परियो रोदासी उभे सत्यो बाजेभिरर्षति मदेषु सर्वधासि यत्सोमचित्रमुख्यं दिव्यं पार्थिवं वसो तन्नः पुनान आभर पुरुषा पुनान आयुषस्त्वयन्नधि परिहिषे हरिः सन्योन्यमासदत् कुविद्वृषण्यन्ते एभ्यः पुनानो गर्भमादधात् या शुक्रन्दो हते पयाः निशत्रास्समवृष्ण्यन्निशुष्मन्निवयस्तिरा दूरे वा सतो अन्ति वा सहिष्मा चरित्रभ्य आवादङ्गोमन्तमिन्वते पवमानः सहस्रिणम्
धियर्ष बृहद्यशो भगवद्भ्यो ध्रुवं रयिम् इषं स्तोत्रभ्य आभरा सवह्निरप्सु दुष्टरो मृज्यमानो गभस्त्योः सोमश्च मूषू सीदति एते धावन्तीन्दवः सोमा इन्द्राय घृष्वायः मत्सरासस्वर्विदाः वृथा क्रीडन्त इन्दवः सधस्थमभ्येकमित् सिन्धोरोर्मा विचक्षरन् आस्मिन् विशङ्गामिन्दवो तथा आतावेन मादिशे यो अस्मभ्यमराव एत उत्के अवेव शङ्काष्ठा वाजिनो अक्रत सतः प्रासा विशुर्मतिम् एते वाता इवोर्वः पर्जन्यस्येव वृष्टयाः अग्नेरीव भ्रमावृथा एते मृष्टा अमर्त्याः सस्रवांसो नुसश्रमुः यक्षन्तः पथोरजाः तन्तुन्वानमुत्तममुनुप्रवता आशता उतेदमुत्तमाय्यम् सोमा असर्ग्रमाशवो मधोर्मधस्य धाराया अभिविश्वा निकाव्या आपावमाननो भरार्यो अदाशुषोगियम् कृधि प्रजापतिरिषाः सोमो अर्षति धर्णसिर्दधान इन्द्रियं रसम् सुवीरो अभिषस्तिपाः अस्य पीत्वा मदानामिन्द्रो वृत्राण्यप्रति जघान जघनच्चनु अभ्योधन् विषुरापो न प्रवता आयतीः पुनाना इन्द्रमाशत त्वंसो अमनर्मादा नः पवस्वतर्षणी सहे सस्नरियो अनुमाद्याः पवस्ववृत्रहन्तमोक्षेभिरनुमाद्याः शुचिः पावको अद्भुतः पवस्वदक्षसाधनो देवेभ्यः पीतये हरे मरुद्भ्यो वायवे मदाः सन्देवैश्वो अभते वृषा कविर्यो नावधिप्रियः वृत्रः देव पीतामहः अरुषो जनयन्गिरः सोमः पवत आजुषक इन्द्रं गच्छन् कविक्रातुः तमामृक्षन्त वाजिनामुपस्थे अदितेरधि विप्रासो अन्व्या धिया तं वेधां मेधया आह्यन्पवमानमधिद्यवे धर्णसिंभूरीधायसम् तं सा नावधीजामयो हरिं हिन्वन्त्यद्रेभिः हर्यतं भूरि चक्षुषम् एष कविरविष्टूतः पवित्रे अधीतोषते पुनानो घ्नन्नपस्रिधाः
एषन्द्रभिर्विनीयते दिवो मूर्धा वृषा सुतः सोमोपने एषु विश्ववित् एष सूर्येण हासते पवमानो अधिद्यवे पवित्रे मत्सरो मदाः एष वाजी हितोन्द्रभिर्विश्वविन्मना सस्पतिः अव्यो वारं विधावते यदि विश्वभाजते धियो नावमर्त्यः वृत्रः देव वीतामः एष सूर्यमरोचयः पवमानो विचर्षणिः विश्वाधामानि विश्ववित् प्रास्यधारा अक्षरं कृष्णः सुतस्य ओजसा देवां अनुप्रभूषतः सुषः सोमतानि ते पुनानाय प्रभूवसो वर्धा समुद्रमुख्यम् रक्षासनो अरारुषत्सनात्समस्य कस्याचित् निदो यत्र मुच्महे प्रधारा अस्य शुष्मिणो वृथा पवित्रे अक्षरन् पुनानो वाचामिष्यते आनशुष्मन् दृढाह्यं वीरवन्तं पुरुस्पृहं पपस्वसो महाराज अप्सुत्वा मधुमत्तमं हरिं हिन्वन्त्यद्रेभिः इन्दमिन्द्राय पीतये प्रसोमा आसस्वाध्या अप्पवमानासो अक्रमुः रयिं गृह्णन्ति चेतानम् तुभ्यं वाता अभिप्रियस्तुभ्यमर्षन्ति सिन्धवः सोमवर्धन्ति ते महाः तुभ्यं गावो आघृतं पयो बभ्रो दुदुह्रे अक्षेतं वरेशिष्ठे अधिसानवे प्रसोमा सोमदस्युतश्रवासेनो मघोनाः सुता विदथे अक्रमुः आदें हंसो यथा गणं विश्वस्यावीवशन्मतिम् अत्यो न गोभिरज्यते अभिगवो नूषतयोषा जारमिव प्रियम् अगन्नादिं यथा हितम् प्रसोमा आसो विपश्चितोपान्नयन्त्यूर्मयाः वनानि महिषा एव सुता इन्द्राय वायवे वरुणाय मरुद्भ्यः सोमा अर्षन्ति विष्णवे अभिब्रह्मेरनूढयः वीर्तस्य मातरः मर्मृज्यन्ते दिवशुषुम् प्रसूवानो धारयातनेन्दुर्हिन्वानो अर्षते वृजद्रढाव्योजसा वृषाणं वृषाभिर्यतं सुन्वन्ति सोममद्रेभिः दुहन्ति शक्मनापयाः अभिमृतस्य विष्टपं दुहते पृष्णीमातरः चारुप्रियतामं हविः
आनः पवस्वधाराया पवमानरयिं पृथुं यया ज्योतिर्विदासीनः त्वया वीरेण वीरवोभिष्यामभृतन्यतः क्षराणो अभिवार्यम् तङ्गीर्भिर्वा आचमीङ्ख्यजं पूनानुं वा आसयामसि सोमञ्जनस्य गोपादिम् असर्जिरथ्यो यथा पवित्रे चम्वो सुतः कार्ष्मन् वाजीन्यक्रमीत् स नो ज्योतिषि पूर्व्यपवामानविरो अदया क्रत्वे दक्षाय नो हिनो स विश्वादाहुषेव सुसोमो दिव्यानि पार्थिवा पवतामान्तरिक्ष्या स सुतः पीतये वृषा सोमः पवित्रे अर्हति विघ्नं रक्षांसि देवयुः सवादीरोचना दिवः पवमानो विधावते रक्षोहावारमव्ययम् सवृत्रः वृषा सुतो वारिवो विदधाभ्यः सोमो वाजमिवासरत् एष उस्किवृषारथो यो वारेभिरर्हति गच्छन्वाजं सहस्रिणम् एतन्त्यं हरितो दशामरमृज्यन्ते अपस्कुवाः या धर्मदा यशुम्भसे एषस्य मध्योरसो वाजष्टे दिवः शिशुः य इन्दुर्वारमावेशत् आसुरर्षबृहन्मते परिप्रियेण धाम्ना यत्र देवा इति ब्रवन् सुत एति पवित्र आत्वशिन्दधा न ओजसा विचक्षाणो विरोचयन् अविवासन्परावतो अथो अर्वावतः सुतः इन्द्राय सिच्यते मधु पुनानो अक्रमीदभिविश्वामृतोऽपि चर्षणिः शुम्भन्ति विप्रन्धीतिभिः गमदिन्द्रं वृषा आसु ध्रुवे सदासिसि नूनो रयिं महामिन्दोऽस्मभ्यं सोम विश्वताः आपावस्वसहस्रिणम् स नः पुनान आभररयिं विस्तोत्रे सुवीर्यं जरितुर्वर्धया गिराः प्रयेगावो न भूर्णायस्त्वेषा अजासो अक्रामुः घ्नन्तः कृष्टामपत्वतम् शृण्वे वृष्टेरिव स्वनः पवमानस्य शुष्पिणाः चरन्ति विद्युतो दिवि सपावस्वविचर्षण आमही रोदासी प्रणा उडाः सूर्यो न रश्मिभिः जनयन् रोचना दिवो जनयन् अप्सु सूर्यं वसा नोगा अपोहरेः
वावृधाना चतुर्वा ये पवन् देवाज सातये सोमा सहस्रपादसः अभिविश्वा निवार्याभिदेवाङ्कृतावृधः सोमः पुनानो अर्षति यो अत्य इव मृज्यते गोभिर्मदाजहर्यतः तङ्गीर्भिर्वासयामसि नन्ति पूर्वथा इन्दुमिन्द्राय पीत पुनानो याति हर्यतः सोमो गीर्भिः परिष्कृतः विप्रस्य मेध्यादुहे इंदुरत्यो नवाजसर्कनिक्रन्ति पवित्र यदक्षारति देवयुः प्रण इंदो महेतना ऊर्मिन्न बिभ्रादर्शति अभिदेवां अयास्याः अयं देवेषु जाग्रविस्सुतयेति पवित्र सोमो याति विदर्शनिः स नो भगाय वाजवे विप्रावीरः सदा वृधः सोमो देवेश्वायामुत् చెప్పండి మేము వెళ్ళిపోతాం చెప్పండి సార్ అయిపోయింది మేము వెళ్ళిపోతాం అని చెప్పండి ओम
తరణి ఇక్కడ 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 ఆగాను వెళ్తూ ఈడ మెల్లగా అటు నుండి పోయి भाभी जरा बैठो ना, बैठ के तभी डालो, हम लोग को भी डालने नहीं आता, दूर तक नहीं जाता यार, तो क्या करेंगे, हम लोग को भी नहीं आ रहा चार కదిలిస్తున్నారండి వాళ్ళు పిల్లలు కదా ఒప్పంటే వెళ్ళిపోతా నాకే అవసరం లేదు, దేవుడు చెప్పింది మీరు ఇద్దరే చూస్తున్నారు, లక్షల మంది చూస్తున్నారు, మీరు ఎవరైతే మొత్తం పోతుంది నాకే పోతుంది చెప్పేస్తా వాళ్ళకి చెప్పిన 10 నిమిషాలు జన్మత మీదకి వస్తుంది రాబట్టే మెయింటైన్ చేసినట్టు ఇప్పటికే 10 నిమిషాలు 45 మినిట్స్ చేశారు, 6:40 నుంచి ఇప్పుడు దాకా 10 నిమిషాలు తీర డోర్ 7కి లైవ్ అయిపోయింది. మా ప్రోగ్రామ్ అయితే కావాలా లేదా టీవీ గురించి అయితే ధర్మం మార్చలేదు, టీవీ గురించి అయితే చెప్తే ఒక హాఫ్ అన్ అవర్ ఎక్కువ పెట్టుకుంటారు చెప్తారు. మీరు వచ్చే ప్రోగ్రామ్ స్టార్ట్ అయ్యింది 4:30 వస్తా అన్నారు, మీ గురించి హాఫ్ అన్ అవర్ ఆగాం పొద్దున ఈ 10కి అయిపోతుంది, 4:30 మొత్తం రెడీ పెట్టుకుని మీ గురించి వస్తారని నేను 5కి వస్తానని చెప్పాను, 4:30కి వస్తానండి. 4:30కి నేను బయలుదేరుతాను. అదే అయిపోయింది, ఒక 10 నిమిషాలు మీరు ఓపిక పడతారు, మీరు ఇట్లా మాట్లాడంటే వేరే డబల్ అయింది. ఇక్కడ దాకా వచ్చారు, అక్కడికి వెళ్ళిపోతాం అయిపోయినా కెమెరా చేయటం పెడతాం. महादेव योगी
Hare
श्रद्धा भक्ति के साथ हर वर्ष की तरह इस वर्ष भी रुक्मिणी पांडुरंग भगवान के चरणों में सूर्य अभिषेक का हर वर्ष भगवान का अभिषेक होता है। तो इस अभिषेक के लिए सभी ब्राह्मण लोगों मेरे छोटे भाइयों को मैं विनती से करता हूँ, जब तक हमारी सांस है यह सेवा भाग्यनगर कोई संग कभी नहीं छोड़ना चाहिए। बस यही मैं संघ के सभी